इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः सुनीलः जोशी। आदौ मुख्य वार्ताः। लोकसभायाः कार्यजातम् अनिश्चितकालाय स्थगितम्। लोकसभायाः अध्यक्षः ओम बिड़लाः उक्तवान् यत् सदनस्य कार्यजातम् आशानुरूपं नैव जातम्। राज्यसभायां 27+100 संविधान संशोधन विधेयकं प्रस्तुतम्। विधेयके राज्याणि केन्द्रशासित प्रदेशाश्च अन्य पश्चवर्ती वर्गाणां नैजीं सूचीं निर्मातुम् अधिकृताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य सायं 4:15 भारतीय उद्योग परिसंघस्य वार्षिकम् उपवेशनम् वीडियो कॉन्फ्रेंस इति दृश्य श्रव्य माध्यमेन संबोधितवान्। देशे 250 कोट्यधिकानि कोविड रोधी सूच्यौषधानि जनेभ्य उपपादितानि। स्वस्थता परिमिति प्रतिशतम् 10.4/75 जाता। केरले सबरीमला मंदिरम् अस्य मासस्य 15 दिनांकतः भक्तजनानां कृते उद्घाटयिष्यते। उत्तर प्रदेशस्य अनेके जनपदाः जलप्लवेन दुष्प्रभाविताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना वाराणसी प्रशासनतः जलप्लवन स्थिति विषये सूचनाः प्राप्य सर्वसंभव सहायता प्रदानम् अपि आश्वासितम्। बिहारे गंगा नद्याः जलस्तरः विवर्धितः। जलप्लव प्रभावित क्षेत्रेषु सुरक्षोद्धार कार्याणि सत्वरं विधीयन्ते। स्वाधीनतायाः अमृत महोत्सवस्य अंगत्वेन फिट इंडिया फ्रीडम रन इति कार्यक्रमस्य द्वितीयं आयोजनं समस्ते देशे अगस्त मासस्य 13 अक्टूबर मासस्य 2 यावत् करिष्यते। अपि च क्रीडायां भारत इंग्लैंड दलयोः मध्ये द्वितीया क्रिकेट निकष स्पर्धा श्वः प्रभृति लंदन नगरस्य लॉर्ड्स क्रीडांगणे भविष्यति। वार्ताः विशदीकृत्य। प्रिय श्रोतारः, समस्तेऽपि देशे समेधमानेन विकरालो कोरोना संक्रमणेन जनसामान्याः भयाकुलाः दरीदृश्यन्ते। अतः भवन्तः प्रार्थ्यन्ते यत् सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, असावधानतां नैवाचरन्तु, सहैव सुरक्षायाः संकल्पत्रयं नूनमेव परिपालयन्तु। मुखावरकं सन्धारयन्तु, दैहिकदौर्यं परिपालयन्तु, पाणिपादं च यथा समयं प्रक्षालयन्तु, औषधम् अपि सावधानतापि। वार्ताः विशदीकृत्य। संसत् सदनम् अनिश्चितकालाय स्थगितं कृतम्। अतः पूर्वं लोकसभायाः अध्यक्षः ओम बिड़लाः हिमाचल प्रदेशस्य पूर्व मुख्यमन्त्रिणः वीरभद्र सिंहस्य निधने शोकं प्राकटयत्। असौ अतः पूर्वं सांसदः केन्द्रीय मन्त्री चापि अवर्तत। संसदेन नित्यानन्द मिश्राय, गोपाल राव माये कराय, सुदर्शन रॉय चौधरीणे चापि श्रद्धांजलयः अर्पिताः। श्री बिड़लाः अस्मिन् सत्रावसरे लोकसभायां सम्पन्न कार्याणां सूचना अपि दत्ता। सदनेन ह्यः 27+100 संविधान संशोधन विधेयकम् अपि सर्वसम्मत्या पारितम्। राज्यसभायां 27+100 संविधान संशोधन विधेयकम् प्रस्तुतम्। विधेयकम् प्रस्तुवता सामाजिक न्यायाधिकारिता मन्त्री डॉ वीरेन्द्र सिंहः उक्तवान् यत् अस्य विधेयकस्य अभ्युपगमनेन राज्याणि केन्द्रशासित प्रदेशाश्च अन्य पश्चवर्ति वर्गाणां सूची निर्माणाय अधिकृताः भविष्यन्ति। अमुना प्रोक्तं यत् अनेन विधेयकेन देशस्य संघीय संरचनां सुदृढीकर्तुम् अपि साहाय्यं प्राप्स्यते। डॉक्टर कुमारः नीट परीक्षायां अन्य पश्चवर्ति वर्गाणां कृते प्रतिशतं 27-मितस्य आरक्षणस्य साम्प्रतिको निर्णयस्य उल्लेखं कुर्वन् उक्तवान् यत् प्रशासनम् अन्य पश्चवर्ति वर्गाणां समुदायस्य कल्याणाय वचनबद्धम् अस्ति। चर्चायाः प्रारम्भं कुर्वन् कांग्रेस दलस्य अभिषेक मनु सिंघवी प्रशासनं जाति आधारितां जनगणनाम् अपि याचितवान्। एषः उक्तवान् यत् प्रशासनम् एतदर्थं किमर्थं संकुचति। अमुना उक्तं यत् भाजपा संयुति युतानि राज्याणि अपि जात्याधारितां जनगणनां याचन्ते। असौ उक्तवान् यत् इदं विधेयकम् 18+2000 वर्षे केन्द्रेण विहित त्रुटेः परिष्काराय आनीतमस्ति। प्रथम स्थगनस्य पश्चात् राज्यसभायाः कार्यजातं 12 पुनः आरब्धे सति अस्मिन् विधेयके
सदने चर्चायै सहमतिः जाता। राष्ट्रव्यापी सूच्यौषधीकरणाभियानान्तर्गतं सम्पूर्णे देशे अधुना यावत् 25 कोटितः अधिकानि कोविड रोधी सूच्यौषधानि जनेभ्य उपपादितानि सन्ति। स्वास्थ्य मन्त्रालयेन सूचितं यत् गतासु 24 घण्टासु 38,000+ एकचत्वारिंशत् लक्षतः अधिकेभ्य जनेभ्य कोविड रोधी सूच्यौषधानि दत्तानि सन्ति। देशे सम्प्रति स्वस्थी भूतानां परिमितिः 0.75/97 प्रतिशता अस्ति। यः 40,000+ रोगिणः संक्रमणतः मुक्ताः अभवन्। सम्पूर्णे देशे ह्यः 38,000+ नवीनानां कोविड रोगिणां पुष्टिः जाता। साम्प्रतं 150,380+3,00,000 रोगिणाम् उपचारः चलति। केरले कोविड संक्रमित जनानां संख्यायाम् अनवरतं वृद्धिं निध्याय श्वः प्रभृति संशोधित दिङ्निर्देशानां क्रियान्वयनं प्रारप्स्यन्ते। केरलस्य मुख्यमन्त्रिणा पिनरई विजयनेन उक्तं यत् अस्मिन् क्षेत्रे साप्ताहिक संक्रमणस्य अनुपातः सम्पूर्ण जनसंख्यायाः 8 भविष्यति। तत्र जनानां गमनागमनं निषिद्धं भविष्यति। ओणं पर्वणि सामूहिकेषु आयोजनेषु अपि प्रतिबन्धः भविष्यति। राजमार्ग वीथिषु अनुज्ञाप्राप्त विक्रेतृभ्यः एव व्यावसायिकी अनुमतिः प्रदास्यते। शबरीमला मन्दिरे प्रतिदिनं केवलं 15,000 श्रद्धालूनां प्रवेशानुमतिः भविष्यति। मन्दिरं मासिको परम्परानुसारं अगस्त 15 उद्घाटयिष्यते। मन्दिरे दर्शनाय केवलं तेभ्यः एव अनुमतिः प्रदास्यते यैः कोविड संक्रमणात् सुरक्षायै द्विवारं सूच्यौषधं स्वीकृतं स्यात् उत वा यैः दर्शनात् 2-70 घण्टा पूर्वं आरटीपीसीआर टेस्ट इत्याख्यं कोविड परीक्षणं कारितं स्यात् तस्य परिणामश्च प्रतिकूलः स्यात्। अवधेयं यत् गतदिने केरलराज्ये 21,121,000 जनाः कोविड संक्रमिताः अभवन्। राज्ये इदानीं 171,985 जनाः उपचाराधीनाः सन्ति। प्रधानमन्त्रिणा स्वकीय संसदीय क्षेत्रस्य वाराणस्याः जलाप्लावनस्य स्थितिविषये समीक्षा कृता। वाराणस्याः जनपदीयेन न्यायाधिकारिणा कौशलराजशर्मणा आकाशवाणी सूचिता यत् प्रधानमन्त्रिणा जलप्लावनस्य स्थितिविषये दूरभाषेण वार्तां कृत्वा सर्वाः सूचनाः अपि अधिगताः। प्रधानमन्त्रिणा पृष्टं यत् जलप्लावनस्य स्थितिं नियन्त्रयितुं संसाधनानि उपलब्धानि सन्ति न वा। जलप्लव प्रभावित जनेभ्यः सर्वाः सहायताः उपलब्धाः सन्ति न वा इति विषयेऽपि मोदिना सम्भाषितम्। श्रीमोदिना इदम् अपि पृष्टं यत् एनडीआरएफ इति दलं अन्यानि दलानि च समुचित रूपेण कार्यं कुर्वन्ति न वा। प्रधानमन्त्रिणा उक्तं यत् यदि का अपि समस्या अस्ति चेत् जनपदीयः न्यायाधिकारी तं साक्षात् दूरभाषं कर्तुं शक्नोति। श्रीमोदिना सर्वसम्भव सहायताम् उपपादयितुम् आश्वासनम् अपि दत्तमस्ति। प्रधानमन्त्रिणा प्रस्तावितेभ्यः जनेभ्यः प्रदीयमान साहाय्य सामग्री विषये अपि सूचना स्वीकृता। युवा कार्यक्रम खेल मन्त्री अनुराग ठाकुरः शुक्रवासरे स्वाधीनतायाः अमृत महोत्सव समारोहस्य अन्तर्गतं राष्ट्रव्यापिनः फिट इंडिया फ्रीडम रन इति कार्यक्रमस्य द्वितीय चरणस्य उद्घाटनं करिष्यति। युवा कार्यक्रम खेल मन्त्री राज्यमन्त्री निशीथ प्रामाणिकः अपि कार्यक्रमे सम्मिलितः भविष्यति। सीमा सुरक्षा बलभटाः केन्द्रीय औद्योगिक बलभटाः केन्द्रीय रक्षितारक्षि बलभटाः रेलवे विभागः नेहरू युवा केन्द्रम् भारत तिब्बत सीमा आरक्षिभटाः राष्ट्रिय सुरक्षा गार्ड भटाः एसएसबी संघटनञ्च देशस्य विभिन्न प्रमुख स्थानेभ्य अन्तर्जालीय माध्यमेन कार्यक्रमे संयुक्ताः भविष्यन्ति। उद्घाटनस्य दिने विभिन्न ऐतिहासिक स्थानेषु 75 कार्यक्रमाः आयोजयिष्यन्ते। युगवदेव अस्मिन् वर्षे अक्टूबर द्वितीया पर्यन्तं प्रतिसप्ताहं 75 जनपदेषु प्रत्येकं जनपदानाञ्च 75 ग्रामेषु तथा च 30,000 शैक्षणिक संस्थानेषु फिट इंडिया फ्रीडम रन इति कार्यक्रमस्य आयोजनं करिष्यते। इति वार्ताः।